नारायण सूक्तम् ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरोध्याताध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यादिदस्यान्तेनाभ्यामुपतिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महतो सन्दरगुं शिलाभिस्तुलं वच्चाकोशसन्निभम् तस्यान्ते सुशिलगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमधश्यायीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तगः तस्य मध्ये वह्निशिखा अणीयोऽध्वाव्यवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखे बभास्वर नीवारशोकवत्तन्वीपीताभास्वच्चणूपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चन्द्रः सोऽक्षरः परमस्वरात् ऋतकं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममेरजागुंसियो अस्कभायदुत्तरगुं सदस्थं विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोस्नेत्रे स्थो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ शान्तिः शान्तिः शान्तिः।